भगवते श्रीशाम्ब सदाशिवाय नमः। हस्तिपालेश्वर महादेवाय नमः। पयस्नानं समर्पयामि। पयस्नानान्ते शुद्धोदकस्नानं समर्पयामि। शुद्धोदकस्नानान्ते आचमनीयं जलं समर्पयामि। विष्णोरसपाजिनः सुरविनो मुखाग्रदृढ आयोगुखिदारिखत भगवते श्रीशाम्ब सदाशिवाय नमः। हस्तिपालेश्वर महादेवाय नमः। दधिस्नानं समर्पयामि। दधिस्नानान्ते शुद्धोदकस्नानं समर्पयामि। शुद्धोदकस्नानान्ते आचमनीयं जलं समर्पयामि। वश्यधाम अनुगवदमावहमादश स्वाहा कृतं वृखभवक्षिहव्यं भगवते श्रीशाम्ब सदाशिवाय नमः। हस्तिपालेश्वर महादेवाय नमः। हृदस्नानं समर्पयामि। हृदस्नानान्ते शुद्धोदकस्नानं समर्पयामि। शुद्धोदकस्नानान्ते आचमनीयं जलं समर्पयामि। मधुस्नानम् उम्बा मधुपातारिताय मधुच्छरन्ति सिन्धवः माधवेन शान्तमुखदेहि हुतबुधो पार्थिवगुणजः पिता मधुमानो भगवतिर्मधुमा अस्तु सोजः माध्वीर्गावो भवन्तु नः। बोधे श्रीशाम सदाशिवाय नमः। हस्तिपालेश्वर महादेवाय नमः। मधुस्नानं समर्पयामि। स्नानान्ते शुद्धाङ्गास्मनीयं जलं समर्पयामि। ॐ मा स्वादिष्टया मदिटया पवस्वसोमधारया इन्द्राय वातवे सुतः भगवते श्रीशाम्ब सदाशिवाय नमः। हस्तिपालेश्वर महादेवाय नमः। शर्करास्नानं समर्पयामि। शर्करास्नानान्ते शुद्धोदस्नान्ते आसनीयं जलं समर्पयामि। ॐ मा पञ्चनद्यः सरस्वतीमभियन्ति स्रोतसः सरस्वती तु पञ्चदासो देशे भवत्सरितः भगवते श्रीशाम्ब सदाशिवाय नमः। हस्तिपालेश्वर गन्धर्वामनस्वामिन्द्रस्वां त्वामुपदेशो राजा विद्वाक्समानस्त्वामिन्द्रस्वां बृहस्पतिः त्वामुपदेशो राजा विद्वाक्समादमुच्यतः देवाहुञ्जाया परिवादमानः विद्वां पुमां पुमाकुजं परिवा महिरिव भोगैः भजेति बाहुञ्जाया हेतिं परिवादमानः वायुनान्दमगनैः कश्यपसत्यायुकं देवे हृदयायुकं तन्नो असुत्र्यायुकं भगवते श्रीराम सदाशिवाय नमः। बालेश्वर महादेवाय नमः। भस्मोदकस्नानं समर्पयामि। भस्मोदकस्नानान्ते शुद्धोदकस्नानं समर्पयामि। शुद्धोदकस्नानान्ते आचमनीयं जलं समर्पयामि।